बदलो नमने मोहनमः ॐ लम्बोदराय नमः विकटाय नमः ॐ विघ्नराय नमः ॐ विघ्नराय नमः ॐ गणाधिपाय नमः ॐ केतवे नमः गणाध्यक्षाय नमः चंद्राय नमः गजानन नमः गजाननाय नमः वक्रतुंडाय नमः शूतकर्णाय नमः शूतकर्णाय नमः स्कंदपूर्वजाय नमः श्रीविघ्नेश्वर षोडशनामस्तोत्रम् सुमुखशैकदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजानन वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजानन वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते तानतः स्कन्दपूर्वजः विघ्नस्तस्य न जायते तानतः स्कन्दपूर्वजः षोडशनामस्तोत्रम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुगणाध्यक्षो बालचन्द्रो गजानन वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते ॐ केतुगणाध्यक्षो बालचन्द्रो गजाननः ॐ केतुगणाध्यक्षो बालचन्द्रो गजानन वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते ॐ सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते विघ्नस्य न जायते विघ्नस्य न जायते विघ्नस्य न जायते विघ्नस्य न जायते